वन्दे लक्ष्मीं परमशिवमयीं शुद्धजम्बुनदां तेजरूपं कनकवसनं सर्वभूषोज्ज्वलाङ्गीं बीजापुरं कनककलशं हेमपद्मं दधाना माद्यं शक्ति सकलजननीं विष्णु वमङ्गसंस्थाम्। ॐ वन्दे लक्ष्मीं परमशिवमयीं शुद्धजम्बुनदां तेजरूपं कनकवसनं सर्वभूषोज्ज्वलाङ्गीं बीजापुरं कनककलशं हेमपद्मं दधाना माद्यं शक्ति सकलजननीं विष्णु वमङ्गसंस्थाम्। ॐ वन्दे लक्ष्मीं परमशिवमयीं शुद्धजम्बुनदां तेजरूपं कनकवसनं सर्वभूषोज्ज्वलाङ्गीं बीजापुरं कनककलशं हेमपद्मं दधाना माद्यं शक्ति सकलजननीं विष्णु वमङ्गसंस्थाम्। ॐ वन्दे लक्ष्मीं परमशिवमयीं शुद्धजम्बुनदां तेजरूपं कनकवसनं सर्वभूषोज्ज्वलाङ्गीं बीजापुरं कनककलशं हेमपद्मं दधाना माद्यं शक्ति सकलजननीं विष्णु वमङ्गसंस्थाम्। ॐ वन्दे लक्ष्मीं परमशिवमयीं शुद्धजम्बुनदां तेजरूपं कनकवसनं सर्वभूषोज्ज्वलाङ्गीं बीजापुरं कनककलशं हेमपद्मं दधाना माद्यं शक्ति सकलजननीं विष्णु वमङ्गसंस्थाम्। ॐ वन्दे लक्ष्मीं परमशिवमयीं शुद्धजम्बुनदां तेजरूपं कनकवसनं सर्वभूषोज्ज्वलाङ्गीं बीजापुरं कनककलशं हेमपद्मं दधाना माद्यं शक्ति सकलजननीं विष्णु वमङ्गसंस्थाम्। ॐ वन्दे लक्ष्मीं परमशिवमयीं शुद्धजम्बुनदां तेजरूपं कनकवसनं सर्वभूषोज्ज्वलाङ्गीं बीजापुरं कनककलशं हेमपद्मं दधाना माद्यं शक्ति सकलजननीं विष्णु वमङ्गसंस्थाम्। ॐ वन्दे लक्ष्मीं परमशिवमयीं शुद्धजम्बुनदां तेजरूपं कनकवसनं सर्वभूषोज्ज्वलाङ्गीं बीजापुरं कनककलशं हेमपद्मं दधाना माद्यं शक्ति सकलजननीं विष्णु वमङ्गसंस्थाम्। ॐ वन्दे लक्ष्मीं परमशिवमयीं शुद्धजम्बुनदां तेजरूपं कनकवसनं सर्वभूषोज्ज्वलाङ्गीं बीजापुरं कनककलशं हेमपद्मं दधाना माद्यं शक्ति सकलजननीं। विष्णु वामाङ्गसंस्थां। ॐ वन्दे लक्ष्मीं परमशिवमयीं शुद्ध जम्बुनदाभं तेजरूपं कनकवसनं सर्वभूषोज्ज्वलाङ्गीं बीजापुरं कनककलशं हेमपद्मं दधाना माद्यं शक्ति सकलजननीं विष्णु वामाङ्गसंस्थां। ॐ वन्दे लक्ष्मीं परमशिवमयीं शुद्ध जम्बुनदाभं तेजरूपं कनकवसनं सर्वभूषोज्ज्वलाङ्गीं बीजापुरं कनककलशं हेमपद्मं दधाना माद्यं शक्ति सकलजननीं विष्णु वामाङ्गसंस्थां।